लक्ष्मी कमलालयाय नमोस्तु दामोदरवल्लभाय नमोस्तु कांति कमलेक्षणाय नमोस्तु भूत्यै भवनप्रसूत्यै नमोस्तु देवादिभिरस्थिताय नमोस्तु नन्दात्मजवल्लभाय सम्पत्कराणि सकलेन्द्रियनन्दनानि साम्राज्यदाननिरतानि सर्वाक्षि त्वद्वन्दनानि दुरिताहरणोद्यतानि मामेव मातये संकलयन्तु मान्ये यत्कटाक्षसमुपासनाविधिस्तेवकस्य सकलार्धसम्पदः सन्तनोति वचनाङ्गमानसे स्वां मुरारि हृदयेश्वरीं भजे सरसिजनयने सरोजहस्ते धवरतरां सुखगन्धमाय शोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरी प्रसीद मह्यं दिग्हस्तिभिः कनककुम्भमुखावसृष्टस्वर्वाहिनी विमलचारु जलप्लुताङ्गीं प्रातन्नमामि जगतां जननीमशेषलोकाधिनाथगृहिणी अमृताब्धिपुत्रीं कमले कमलाक्षवल्लभे त्वं करुणापूर्णतरङ्गितैरपाङ्गैः अवलोकय माम किञ्चनानां प्रथमं पात्रमकुदित्रिमं दयायाः बिल्वाटवी मध्यहस्तरोजे सहस्रवत्रे सुखसन्निविष्टाम् अष्टापदाम्बोरः पाणिपद्मां सुवर्णवर्णां प्रणमामि लक्ष्मीं कमला